अस्तु स्वामिपादागताः नमस्काराः। नमस्कारः नमस्कारः। सत्यम् आरभामः। आरम्भः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमुदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वेदव्यासः सरस्वत्याः तटे एकान्ते उपविश्य सूर्यस्य उदयकाले प्रातःकाले सः ऋषिः जनानां क्षेमः केन प्रकारेण भवेत् इति चिन्तयामास इति विषयः पञ्चदशे श्लोके उक्तः। चतुर्दशे पञ्चदशे च श्लोके वेदव्यासः सरस्वत्याः तटे उपविश्य चिन्तयामास। परावरज्ञः स ऋषिः कालेन अव्यक्तरमहसा युगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिः ह्रासं च तत्कृतम् अश्रद्धानां निस्सत्त्वान् दुर्मेधान् ह्रसितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यत् दध्यौ चिरम् अमोघदृक्। अत्र श्लोकत्रयस्य साकमेव अन्वयः। अस्मिन् श्लोकत्रये एकमेव क्रियापदं वर्तते। तथा च श्लोकत्रितयस्य आहत्य एकवारम् अन्वयः वक्तव्यः। प्रथमतः अभिप्रायं वदामि। श्लोकत्रये किमुच्यते इति चेत् भगवान् वेदव्यासः बदरीक्षेत्रे एव स्थित्वा समग्रं लोकं दध्यौ, नाम दध्यौ इति तु ध्यै चिन्तायाम् इति धातुः, तस्य लिट्लकारः। लट्लकारे तावत् ध्यायति इति भवति। ध्यायति नाम ध्यानं करोति, नाम अंतर्दृष्ट्या पश्यति। दध्यौ इति लिट्लकारः, अंतर्दृष्ट्या दृष्टवान् इत्यर्थः। ज्ञानचक्षुषा अपश्यत्। अयं वेदव्यासः ज्ञानदृष्टिः खलु। अतः ज्ञानदृष्टिः नाम अंतर्दृष्ट्या अतः लोकं सः अपश्यत्। तत्र युगवशात् कालवशात् सर्वोपि धर्मः ह्रासं प्राप्तवान्। त्रेतायुगे यावान् धर्मः आसीत् तावान् धर्मः द्वापरयुगे नास्ति। कलियुगे ततोपि धर्मस्य अवनतिः जाता। अतः युगधर्म व्यतिकरं प्राप्तं कालं युगे युगे दृष्ट्वा। युगे युगे इति तु सर्वस्मिन् युगे इत्यर्थे तत्र वीप्सा दृश्यते। यत्र यत्र धूमः तत्र तत्र वह्निः इत्यत्र यत्र यत्र इति द्विवारं किमर्थमुच्यते? सर्वस्मिन् अधिकरणे धूमाधिकरणे इति सर्वस्मिन् धूमाधिकरणे इति व्याप्तिग्रहणाय यत्र यत्र इति द्विवारम् उच्यते। ये ये मनुष्याः ते ते बुद्धिमन्तः इति द्विवारम् उच्यते चेत् तत्र व्याप्तिः गृह्यते। सर्वेषु मनुष्येषु बुद्धिरस्ति इति व्याप्तिग्रहणाय ये मनुष्याः ते सर्वे बुद्धिमन्तः इति व्यवहारः क्रियते। तद्वत् अत्र युगे युगे भुवि युगधर्मव्यतिकरः प्राप्तः इत्यस्य अर्थः सर्वस्मिन् युगे धर्मव्यतिकरः, धर्मस्य ह्रासः जायते। तेन किं भवति? भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम्
यदा तत्कृतं नाम धर्मह्रास धर्मव्यतिकरेण कृतम् इदं तेन तन्निमित्तकं किं तत् शक्तिह्रासः तथा च धर्मनाशः भवति तदा शक्तिह्रासः भवति केषां शक्तिह्रासः भौतिकानां च भावानां शक्तिह्रासः भवति इत्थञ्च अत्र विषयद्वयम् उच्यते एकः विषयः चेतनेषु धर्मस्य ह्रासः द्वितीयः विषयः अचेतनेषु शक्तिह्रासः चेतनेषु धर्मस्य ह्रासः ह्रासो नाम न्यूनता नाशः एवं अभौतिकेषु भौतिकेषु शक्तेः ह्रासः को अभिप्रायः भौतिकाः भावाः इत्युक्ते नद्यादयः नदी पर्वत तीर्थक्षेत्रादयः भौतिकाः भावाः भवन्ति नद्यादीनां महत्ता भवति कृतयुगे गंगायाः यादृशी महत्ता आसीत् तादृशी महत्ता त्रेतायुगे वा द्वापरयुगे वा नास्ति त्रेतायुगे यादृशी महत्ता तादृशी महत्ता द्वापरयुगे नास्ति कलियुगे भौतिकानां भावानां तेषां सर्वा शक्तिः ह्रसिता भवति नाम कलियुगे गंगायाः शक्तिः अत्यन्तं क्षीणा भवति एवं पर्वत तीर्थक्षेत्रादीनां शक्तिः अपि कलियुगे अत्यन्तं क्षीणा भवति एतत् सर्वं पश्यति वेदव्यासः भौतिकानां च भावानां भौतिकानां पञ्चभूतसम्बन्धिनां भावानां वस्तूनां शक्तिह्रासञ्च तत्कृतं धर्मह्रासेन अथवा कालकृतम् इत्यपि वक्तुं शक्यते पूर्वं कालः प्रसक्तः अतिवेगवान् कालः पूर्वं प्रसक्तः तेन कृतं शक्तिह्रासञ्च दध्यौ तदपि सः चिन्तितवान् एवं अश्रद्धदानान् निस्सत्त्वान् दुर्मेधान् ह्रसितायुषः जनाः कीदृशाः सन्ति जनानां विशेषणम् अधिकं ददाति तत्र अश्रद्धदानां येषु श्रद्धा नास्ति जनेषु कलियुगे तादृशी स्थितिः जायते निस्सत्त्वाः सत्त्वं नास्ति दुर्मेधान् मेधाशक्तिः नास्ति ह्रसितायुषः आयुः अपि ह्रसितं भवति तथा च कलियुगे विद्यमानानां जनानां दुर्भरस्थितिः अत्र वर्ण्यते अश्रद्धदानाः इति श्रद्धा अत्यन्तम् अपेक्षितः एकः गुणः श्रद्धा नाम कः श्रद्धा नाम तत्र श्रत् धा इति शब्दद्वयं मिलितम् अस्ति श्रत् इति शब्दस्य ज्ञानम् इत्यर्थः धा इत्यस्य किं भावः इत्यर्थः ज्ञानं भावः अथवा बुद्धिः भावः सर्वत्र बुद्धेः भावस्य च मेलनम् अपेक्षितं सा एव श्रद्धा श्रद्धा नाम ज्ञात्वा तद्विषये भावः स्यात् चेत् सः श्रद्धा इत्युच्यते केवलं ज्ञानं श्रद्धा इति नोच्यते केवलं भावुकता श्रद्धा इति नोच्यते भावुकतायाः ज्ञानस्य च मेलनं श्रद्धा इत्युच्यते नाम विषयः सम्यक् ज्ञातः कश्चन वदति अहं तु समग्रं ऋग्वेदम् अधीतवान् यं कमपि विषयं भवन्तः पृच्छन्तो ऋग्वेदे कस्मिन् मण्डले कस्मिन् अध्याये कस्मिन् मन्त्रे सः विषयः अस्ति इति अहं वक्तुं पारयेयम् अहं सर्वज्ञः वर्ते ऋग्वेदविषये इति वदति एवं सः सर्वज्ञः सर्वं जानाति तद्विषये परन्तु सः वदति ऋग्वेदे एवम् अस्ति इति सर्वं जानामि परन्तु ते ऋषयः सन्ति खलु सम्यक् बुद्धिः नास्ति तेषां किमपि दृष्टवन्तः किमपि लिखितवन्तः वेदे इति वदति एतस्य किमस्ति वेदविषये समग्रज्ञानमस्ति परन्तु वेदविषये भावुकता नास्ति भक्तिः नास्ति केवलं ज्ञानमस्ति परन्तु भावः नास्ति ज्ञानं केवलमस्ति चेत् तस्य ज्ञानस्य महत्ता नास्ति तज्ज्ञानं किमुच्यते शुष्कपाण्डित्यम् इत्युच्यते तत् पाण्डित्यस्य बलं नास्ति यतः जानाति सर्वं ऋग्वेदे किमस्ति यजुर्वेदे किमस्ति सर्वं जानाति परन्तु तद्विषये श्रद्धा नास्ति तस्य नाम तद्विषये भावुकता नास्ति
एवं नास्ति चेत् केवलं बुद्धिरस्ति चेत् तस्य महत्त्वं नास्ति, शुष्कपाण्डित्यं तद्भवति। केषाञ्चन एवं भवन्ति, सम्यक् तस्मिन् विषये भावः तेषां भक्तिः भवति, परन्तु तद्विषये ज्ञानं न भवति। तद्यथा गतानुगतिको लोकः इति एकः प्रसिद्धः श्लोकः अस्ति। गतानुगतिको लोकः न लोकः पारमार्थिकः। कश्चन गङ्गास्नानार्थं गतवान्, गङ्गायां स्नानं कर्तव्यम्, एकं ताम्रपात्रं स्वीकृत्य स्नानार्थं सः नीतवान्। तत्र स्नानं कर्तव्यम्, अत्र आगत्य अनन्तरं पात्रेण जलं गृहीतव्यं, परन्तु स्नानात् प्राक् पात्रं कुत्रापि स्थापनीयं खलु। तत्र अनेके जनाः सन्ति, तदर्थं सः किम् अकरोत्, तत्र पुलिने शैकते, गङ्गायाः शैकतमध्ये पुलिने तत् पात्रं स्थापितवान्। संस्थाप्य तस्य उपरि किञ्चित् शैकतं स्थापितवान्। शैकतं नाम सैण्ड्। ततः गङ्गायाः शैकतं यद्वर्तते पुलिनं, तत् पुलिनं तदुपरि स्थापितवान्। तत्र सम्यक् स्थापनीयम्, अन्यथा तु अनन्तरम् आगत्य कुत्र मम ताम्रपात्रमस्ति इति कथं ज्ञातव्यं। तदुपरि किञ्चित् बृहत् शैकतं संस्थाप्य शैकतेन एकं लिङ्गाकारं सः कृतवान्। एवं कृत्वा स्नानार्थं गतवान्। स्नानं कृत्वा आगच्छति, पश्यति सर्वत्रापि लिङ्गानि भवन्ति। तत्र आगताः किं दृष्टवन्तः, एषः किं करोति इति अपश्यन्। तत्र एकं पुलिनेन लिङ्गं कृत्वा सः स्नानार्थं गतवान् खलु। तदा अन्येपि विज्ञातवन्तः, ओ एवम् अत्र सम्प्रदायः अस्ति, स्नानात् प्राक् पुलिनेन एकं लिङ्गाकारं विन्यस्य अनन्तरं स्नातव्यम् इति अत्र नियमः इति कृत्वा तेपि एकैकं लिङ्गं कृत्वा एतस्य स्नानसमाप्तेः परम् आगच्छति, सर्वत्रापि लिङ्गाकारः वर्तते। सः कुत्र तस्य पात्रं पश्यति, तस्य पात्रं नष्टं। तदर्थं वदति गतानुगतिको लोकः न लोकः पारमार्थिकः, गङ्गासैकता मात्रेण नष्टं मे पात्रभाजनम् इति। एवम् अत्र किं कुर्वन्ति जनाः, केवलं भावः तेषु, ओ लिङ्गाकारतया विन्यासः कर्तव्यः, किमर्थं कृतं तेन तत् न चिन्तयन्ति ते। तेषां तु ज्ञानं नास्ति, केवलं श्रद्धा वर्तते, केवलं भावः वर्तते, भावुकता वर्तते। विना ज्ञानं केवलं भावः भवति चेत् तस्य अन्धश्रद्धा इति व्यवहारः। श्रद्धा इति व्यवहारः नास्ति, अन्धश्रद्धा इत्युच्यते। केवलं ज्ञानमस्ति, श्रद्धा एव नास्ति चेत् तस्य शुष्कपाण्डित्यम् इति व्यवहारः। ज्ञानपुरस्सरं या भावुकता सा एव श्रद्धा इति शब्देन कथ्यते। अतः अत्र अस्मिन् काले, कलिकाले, कलियुगे जनाः अश्रद्धधानाः, तेषु श्रद्धा नास्ति। किमपि अतीन्द्रियं वस्तु ते न श्रद्धते, अश्रद्धावन्तः। श्रीमद्भागवत कथां शृणु इति पिता पुत्रं वदति चेत् पुत्रः वदति, भागवत कथा श्रवणेन किम् उदरं पूर्यते, किमर्थं श्रोतव्यम् इति। श्रद्धा नास्ति, केवलं बुद्धिः चलति। अश्रद्धदानाः। एवं निस्सत्त्वाः। सत्त्वं नाम अनेके अर्थाः वर्तन्ते सत्त्वशब्दस्य। सत्त्वं नाम बलम् इति एकः अर्थः। कलियुगे मनुष्याणां शरीरे बलं न भवति। यथा पूर्वस्मिन् काले हनूमतः बलं शृणुमः, भीमसेनस्य बलं द्वापरकाले शृणुमः, परन्तु कलियुगे तादृशानां वार्तामपि न शृणुमः। कलियुगे निस्सत्त्वाः, शरीरसत्त्वं, शक्तिः रसिता भवति। एवं दुर्मेधाः। मेधाशक्तिः नाम नूतनविषयाणाम् आविष्करणशक्तिः। सूर्यम् एकदा पश्यति चेत् सः सूर्यविषये सहस्रं जानाति, अन्यस्य उपदेशं विना। श्रीमद्भागवतस्य एकं श्लोकं शृणोति चेत् उपदिष्टः अर्थः एकः चेत् एषः चतुर्विधम् अर्थं तद्विषये जानाति। तादृशी शक्तिः यस्य अस्ति सः मेधावी इत्युच्यते। तस्मिन् विद्यमाना शक्तिः मेधाशक्तिः इत्युच्यते। अत्र दुर्मेधान्, एते जनाः दुर्मेधाः, मेधाशक्तिः अत्यन्तं क्षीणा वर्तते कलियुगस्थेषु जनेषु। अस्तु, आयुः अपि नास्ति, ह्रसित आयुषः। कृतयुगे, त्रेतायुगे पश्यामः 60,000 वर्षपर्यन्तं ते राज्यादिकं कुर्वते स्म। के
इदानीं दशरथः 60,000 वर्षपर्यन्तं राज्यभारं चकार। श्रीरामचन्द्रः 13,000 वर्षपर्यन्तं राज्यभारं चकार। एवं त्रेतायुगे सहस्रवर्षपरिमितः कालः आयुः आसीत्। द्वापरयुगे तावत् तत्र 800वर्षपर्यन्तं जीवनं दृश्यते द्रोण, कृप, द्रुपद, भीष्मादिषु। अतः तत्रापि आयुः अत्यन्तं वृद्धम् आसीत्। परन्तु कलियुगे किं जातं, ह्रसितायुषः, तेषां 100 अपि पूर्णतया आयुः नास्ति। 100 आयुः अपि अनेके न जीवन्ति। अतः एते ह्रसितायुषः जातः। ह्रसितम् आयुः येषान्ते ह्रसितायुषः, आयुषः ह्रासः येषु जातः तादृशाः वर्तन्ते जनाः। ह्रसितायुषः इति प्रथमा विभक्ति, द्वितीया विभक्ति बहुवचनं। ह्रसितायुः, ह्रसितायुषौ, ह्रसितायुषः, ह्रसितायुषं, ह्रसितायुषौ, ह्रसितायुषः इति द्वितीया विभक्ति बहुवचनं। तादृशान् अपि च दुर्भगांश्च जनान् वीक्ष्य, अपि च दुर्भगाः एते। भगशब्दः भाग्यम् इत्यर्थे व्यवह्रियते। दुष्टं भगः येषु ते दुर्भगाः नाम भाग्यहीनाः इत्यर्थः। भाग्यम् इत्यस्य अर्थः एतेषां प्रयत्नं विना सुखप्राप्तिः भाग्यम्। प्रयत्नपूर्वकं सुखप्राप्तिः भवति चेत् तद् भाग्यमिति नोच्यते। प्रयत्नात् लब्धं, परन्तु विना प्रयत्नं यत् सुखं प्राप्यते, एषः एवमेव उपविष्टवान्, अर्जनाय प्रयत्नं न कृतवान्, तत्रैव कश्चन भक्ष्यभोज्यमानीय तस्मै भोजनाय ददाति चेत् तस्य भाग्यं तत्। भाग्यं नाम विना प्रयत्नं तस्य सुखप्राप्तिः, सुखभोगसाधनप्राप्तिः लभ्यते चेत् तद् भाग्यम् इत्युच्यते। पूर्वस्मिन् काले तादृशं भाग्यं जनेषु आसीत्। कलियुगे तु एते दुर्भगाः जाताः, भाग्यरहिताः जाताः। तादृशान् जनान् वीक्ष्य नाम दुःखयुक्तान् जनान् वीक्ष्य कः, भगवान् वेदव्यासः बदरीक्षेत्रे तिष्ठन्नेव लोकं सर्वम् अत्यन्तं दुर्भगं वीक्ष्य मुनिः कथं वीक्ष्य, दिव्येन चक्षुषा, दिव्येन चक्षुषा। अस्माकं चक्षुः लौकिकं चक्षुः, दिव्यं चक्षुः अस्माकमप्यस्ति, परन्तु तस्य चक्षुषः उपयोगं वयं न कुर्मः। अन्तश्चक्षुः इति तस्य नाम। अन्तश्चक्षुः यदा अस्माभिः प्रसार्यते तदा भूतभव्यभविष्यत्काल भूतभव्यवर्तमानकालिकान् सर्वान् ज्ञातुं तादृशस्य चक्षुषः शक्तिरस्ति। सिक्स्थ सेन्स् इत्युच्यते खलु, तत् तादृशं ज्ञानं दिव्यं चक्षुः इत्युच्यते। तत्तु विशेषज्ञानिनां निरन्तरं कार्यशीलं भवति, अन्येषां तु यदा कदाचित् कार्यं करोति। केषाञ्चित् तादृश सिक्स्थ सेन्स् इत्यदस्ति, तत् कर्म एव न करोति अस्मत्सदृशानाम्। अतः एषः वेदव्यासः ज्ञानी साक्षात् नारायणांशः, सः दिव्येन चक्षुषा इमान् जनान् सर्वान् दुर्भगान् ह्रसितायुषः दुर्मेधान् निस्सत्त्वान् अश्रद्धदानांश्च वीक्ष्य सर्ववर्ण किम् अकरोत्, दध्यौ, ध्यानं चकार। किं कर्तव्यं, दुःखितानां येषां जनानां दुःखस्य अपनोदाय एतेषां सर्वेषां सुखस्य प्राप्तये मया किं कर्तव्यम् इति सः सर्ववर्णाश्रमाणां यद्दध्यौ चिरम् अमोघदृक्। अमोघदृक्, मोघो नाम व्यर्थः, अमोघः नाम अव्यर्थः सार्थकः। अमोघा दृक् यस्य सः अमोघदृक् नाम सार्थकदृष्टिमान्, सः यच्चिन्तयति तत्सर्वं सार्थकं भवति। मोघदृक् अमोघदृक् इति शब्दद्वयं शास्त्रेषु तत्र प्रयुज्यते। मोघदृक् कः, निरन्तरं मनोरथशीलः यः वर्तते सः मोघदृक्। केवलं चिन्तयति, किं चिन्तयति, अहं तादृशः भवेयं, श्वः वृष्टिः भवति, वृष्टेः भवनानन्तरं मम प्रदेशे सर्वत्रापि बीजाः उप्यन्ते, बीजवपनानन्तरं तत्र बहु कृषिसम्पत् आगच्छति, धान्यसम्पदा, अहम् एवं क्रीडामि, अनन्तरं विवाहो भविष्यति, तदनन्तरं राजा भवामि, किमपि किञ्चित् चिन्तयति, परन्तु किमपि न भवति। अनन्तरं स्वप्नदर्शनमिव तत्सर्वं तथैव उत्पद्यन्ते विनश्यन्ते दरिद्राणां मनोरथाः इति। एते दरिद्राः
तेषाम् आशा आकांक्षा उत्पद्यते नश्यति, तेन किमपि फलमेव नास्ति। परन्तु ये ज्ञानिनः, ये तु श्रेष्ठाः, ये तु साधकाः भवन्ति, ते यत् चिन्तयन्ति तत् तथैव भवति। एकदा एवं भवेत् इति चिन्तयति चेत् तत् तथैव उत्तरत्र तेन साध्यते। एवं ये चिन्तयन्ति ते तु अमोघदृशः इत्युच्यन्ते। वेदव्यासः अमोघदृक् नाम, दृक् नाम दर्शनं, चिन्तनं। यत् चिन्त्यते तत् अमोघं नाम व्यर्थं न भवति। यत् चिन्तितं तत् तथैव क्रियते इत्यर्थे अमोघदृक् इति श्रेष्ठं विशेषणं भवति वेदव्यासाय। अमोघदृक् अयं वेदव्यासः सर्ववर्णाश्रमाणां जनानां यत् दध्यौ, तत्र ब्राह्मणाः भवन्ति, वैश्याः भवन्ति, क्षत्रियाः भवन्ति, शूद्राः भवन्ति, सर्वे वर्णाः, एवं सर्वे आश्रमाः। आश्रमाः इत्युक्ते ब्रह्मचर्याश्रमे भवन्ति, गृहस्थाश्रमे भवन्ति, वानप्रस्थाश्रमे भवन्ति, सन्यासिनः अपि भवन्ति। एवं चतुर्षु आश्रमेषु, चतुर्षु वर्णेषु, सर्वेषु ये भवन्ति तेषाम् उद्धारः कथं भवेत् तथा अयं चिरं दध्यौ। चिरं नाम दीर्घकालं यावत्, दध्यौ नाम ध्यानं चकार। ध्यै चिन्तायाम् इति धातोः लिट्लकारि रूपं दध्यौ, दध्यतुः, दध्युः, दद्धिता, दध्यात, दध्यतुः, दध्या, दध्यौ, दद्धिव, दद्धिम। ध्यै चिन्तायाम् इति धातोः सकर्मकात् कर्तरि परस्मैपदिनः लिटि प्रथमपुरुषे एकवचने दध्यौ इति रूपम्। अमोघदृक्, अत्र विग्रहवाक्यं कथम्? अमोघ न मोघा अमोघा, अमोघा दृक् यस्य सः अमोघदृक्। अत्र दृश्य शब्दः, दृक् दृशौ दृशः इति शब्दः गच्छति। दृश्य शब्दस्य दर्शनं, ज्ञानम्, इच्छा इत्यर्थः। अमोघा दृक्, दृश्य शब्दः स्त्रीलिङ्गे भवति, तदर्थम् अमोघा दृक् यस्य सः अमोघदृक् इति पुल्लिङ्गे शब्दः तिष्ठति। सर्ववर्णाश्रमाणां, वर्णाः तत्र वर्तन्ते। वस्तुतः वर्णशब्दस्य अर्थः, वर्णो नाम वर्णो नाम कः? वस्तुतः वर्णशब्दस्य कलर् इत्यर्थः। वर्णशब्दस्य कलर् इत्यर्थः। तत्र रक्तवर्णः, श्वेतवर्णः, पीतवर्णः, कपिलवर्णः, कपिशवर्णः, एवं वर्णाः सहस्रं वर्णाः भवन्ति। वर्णशब्दः कलर् इत्यर्थे वस्तुतः व्यवह्रियते। परन्तु ब्राह्मण क्षत्रिय वैश्य शूद्राख्य चत्वारः वर्णाः, चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः गीतायां कृष्णः वदति। चतुर्वर्णाः भवन्ति। चतुर्वर्णाः इत्यस्य अर्थः कः? 4 कलर्स् इत्यर्थः। चतुर्वर्णाः नाम 4 कलर्स् इत्यर्थः। किं कलर् भवति? कलर् नाम तेषां शरीरवर्णः किम् अत्र उच्यते? न तथा। कलर् इत्युक्ते आत्मस्वभावः उच्यते। वर्णशब्दः आत्मस्वभावं वक्ति। आत्मनः स्वभावः। सामान्यतः संस्कृतभाषायामपि एवं व्यवहारः अस्ति। एकः मम मित्रं भवति, अस्माकं सुहृत् भवति, सः निरन्तरं मम क्षेमम् एव चिन्तयति इति ज्ञायते, तथा एव व्यवहरति। कदाचित् कस्मिंश्चित् विषये तस्य वास्तवः स्वभावः एवं नास्ति इति ज्ञातम्। अयं वस्तुतः दुष्टः अस्ति, मम शत्रुरस्ति, मम सन्निधौ केवलं सुहृदिव व्यवहारं कुर्वन् अस्ति इति विषयः कदाचित् ज्ञायते। तदा व्यवहारः कथं भवति इत्युक्ते, ओ एतस्य पुरुषस्य वर्णः इदानीं परिवृत्तः इति। वर्णः परिवृत्तः, वर्णः स्पष्टं ज्ञातः इत्युक्ते तस्य स्वभावः ज्ञातः इत्यर्थः। तथा च वर्णशब्दः स्वभावः इत्यर्थे अपि प्रयुज्यते। तथा च चातुर्वर्ण्यम् इत्यस्य अर्थः चतुर्विध स्वभावोपेताः जनाः लोके सन्ति इति। तत्र एकः स्वभावः भवति, निरन्तरं शौचं, भगवच्चिन्तनं, भगवद्विषये प्रवचनं, भगवतः एव विषये निरन्तरं तपःकरणम् इत्यादि स्वभावः यस्मिन् भवति सः ब्राह्मणः इत्युच्यते। यस्य तु बाहुबले एव प्रीतिः, सर्वदा ये दीनाः भवन्ति प्रवर्तते, यश्च हस्ते शस्त्रं गृहीत्वा एव सर्वदा तिष्ठति, तादृशपुरुषः क्षत्रियः इत्युच्यते। यस्तु
निरन्तरं व्यवहारः एतेषां त्रयाणां सेवायाम् उपकरणे शुश्रूषायाम् एव आसक्तः भवति सः शूद्रः इत्युच्यते। तथा च अत्र शूद्रस्य पुत्रः इत्यर्थे एवं व्यवहारः न, परन्तु मुख्यतः स्वाभाविको ब्राह्मणादिः शमाद्यैरेव विद्यते इत्यादि प्रमाणम् अनुसृत्य स्वभावम् अनुसृत्य वर्णचतुष्टयं भवति। तादृश चतुर्विधवर्णोपेतानाम् अपि जनानां यः क्षयः कालनिमित्तं सञ्जातः तस्य क्षयस्य परिहारः कथं भवेत्, एवं सर्व आश्रमाणामपि एतादृश क्षयस्य परिहारः कथं भवेत्, पुनः तेषां यथास्थाने स्थितिः कथं भवेत् इत्येवम् अमोघदृक् व्यासः चिरं दध्यौ। न केवलम् अल्पकालं यावत् ध्यानं चकार, किन्तु चिरं नाम दीर्घकालं यावत् सः दध्यौ नाम ध्यानं चकार। अत्र चिरम् इति तु अव्ययं, चिरम् इति अव्ययं, चिरेण इति अव्ययं, चिरात् इति अव्ययं, चिरस्य इति अव्ययं। तत् दर्शने तावत् तत् विभक्तिः इव दृश्यते, परन्तु चिरं, चिरेण, चिराय, चिरात् इत्येवं चतुष्टयम् अव्ययम् एव भवति। चिरं दध्यौ नाम दीर्घकालं यावत् सः ध्यानं चकार। ध्यानं कृत्वा वेदव्यासः किं चकार, वेदविभागं चकार। तथा च वेदविभागस्य विषयः उत्तरत्र श्लोके वर्तते। तं विषयं श्वः मेलनावसरे पश्यामः। कृष्णार्पणमस्तु। धन्यवादः। बहु बहु धन्यवादः। धन्यवादः। अद्भुतं प्रवचनम्, अद्भुतं, धन्यवादः।